श्रीकृष्णाय परब्रह्मणे नमः। श्रीमन्नारायणीयं दशकम् 85। ततो मगधभूभृता चिरनिरोधसङ्क्लेशितम् सताष्टकयुतायुधद्वितयमीश भूमिभृताम् अनाथशरणाय ते कमपि पूरुषं प्राहिनोत् अयाचत समागध क्षपणमेव किं भूयसा इयासुरभिमागधं तदनु नारदोदीरितात् युधिष्ठिरमखोद्यमात् उभयकार्यपर्याकुलः विरुद्धजयिनोद्वरात् उभयसिद्धिरिद्युद्धवे शशंसुषिनिजैः समं पुरमियेथ युधिष्ठिरी अशेषदयितायुते त्वयि समागते धर्मजो विजित्य सहजैर्महीं भवदपाङ्गसंवर्धितैः श्रियं निरुपमां वहन्नहः भक्तदासायितं भवन्तमयि मागधे प्रहितवान् स भीमार्जुनम् गिरिव्रजपुरं गतास्तदनु देवयूयं त्रयो यया च समरोत्सवं द्विजमिषेण तं मागधम् अपूर्णसुकृतं त्वमुं पवनजेन सङ्ग्रामयन् निरीक्ष्य सह जिष्णुना त्वमपि राजयुध्वा स्थितः अशान्तसमरोद्धतं विटपपाटनासंज्ञया निपात्य जरसः सुतं पवनजेन निष्पाटितं विमुच्य नृपतीन्मुदा समनुगृह्य भक्तिं परां दिदेशितगतस्पृहान् अपि च धर्मगुप्त्यै भुवः प्रचकृषि युधिष्ठिरे तदनुराजसूयाध्वरम् प्रसन्नभृतकीभवत् सकलराजकव्याकुलम् त्वमप्ययि जगत्पते द्विजपदावने जादिकम् चखर्थ किमुखत्यते नृपवरस्य भाग्योन्नतिः ततः सवनकर्मणि प्रवरमग्रयपूजाविधिं विचार्य सह देव वागनुगतः सधर्मात्मजः व्यदत्त भवते मुदा सदसि विश्वभूतात्मने तदा ससुरमानुषं भुवनमेव तृप्तिं दधौ ततः सपदि चेदिपो मुनिनृपेषु तिष्ठत्स्वहो सभा जयति को जडः पशुपदुर्दुरूटं वटुम् इति त्वयि च दुर्वचो विततिमुद्वमन्नासनात् उदापददुदायुधः समपतन्नमुं पाण्डवाः निवार्य निजपक्षगान् अभिमुखस्य विद्वेषिणः त्वमेव जहृषे शिरो धनुजदारिणा स्वारिणा जनुस्त्रितयलब्धया सततचिन्तया शुद्धधीः त्वया स परमेकताम् अधृतयोगिनां दुर्लभाम् ततः सुमहिते त्वया क्रतुवरे निरूढे जनो ययौ जयति धर्मजो जयति कृष्ण इत्यालपन् खलः स तु सुयोधनो दुतमनः सपत्नश्रिया मयार्पितसभामुखे स्थलजलभ्रमात् अभ्रमीत् तदा हसितमुत्थितं द्रुपदनन्दना भीमयोः अपाङ्गकलया विभो किमपि तावदुज्जृम्भयन् धराभरनिराकृतौ सपदि नाम बीजं वपन् जनार्दनमरुत्पुरीनिलय पाहि मामामयात्। श्रीकृष्णाय परब्रह्मणे नमः।